प्यारे भक्तों, आज शनिवार का दिन शनिदेव को है और यदि शनिवार के दिन कोई व्यक्ति शनिदेव को प्रसन्न कर देता है तो ऐसे व्यक्ति के जीवन में शनिदेव की कुदृष्टि सदा के लिए समाप्त हो जाती है। और यदि किसी व्यक्ति के जीवन में 7.5 चल रही हो तो वह भी सदा के लिए समाप्त हो जाती है। इसीलिए आज जिस मंत्र को हम आपको सुनाने वाले हैं वह मंत्र सबसे शक्तिशाली मंत्र है, जिसको यदि कोई व्यक्ति एक बार भी जाप कर ले तो शनिदेव ऐसे व्यक्ति पर अपनी न्याय की दृष्टि सदा बनाए रखते हैं और ऐसे घर में सदा ही सुख शांति बनी रहती है। किसी भी प्रकार का कोई भी ऐसा कार्य नहीं होता जिससे जीवन में दुख तकलीफ आए। किंतु यदि आप इस मंत्र का जाप करने में असमर्थ हैं तो आपको केवल इस मंत्र को आज पूर्ण श्रद्धा के साथ अपने मोबाइल पर लगाकर सुनना है और इसे शुरू से लेकर अंत तक चलने देना है। तो चलिए इस प्रभावशाली मंत्र की शुरुआत करते हैं। यदि आपको हमारा यह वीडियो पसंद आए तो इस वीडियो को लाइक करें, कमेंट सेक्शन में जय शनिदेव भगवान की ज़रूर लिखें और हमारे चैनल गुप्त मंत्र ज्ञान को सब्सक्राइब करें। आइए शनिदेव का प्रभावशाली मंत्र शुरू करते हैं। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं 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 छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भुतं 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 तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं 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 छायामार्तण्डसम्भुतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं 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 तं नमामि शनैश्चरम्।